श्री हनुमान जय जय हनुमान। श्री हनुमत् पंचरत्नम। वीता किल विषयेच्छं जातानन्दाश्रुपुलकमत्यच्चं सीतापतिदूताद्यं वातात्मजमध्य भावये हृद्यं तरुणारुणमुखकमलं करुणारसपूरपूरितापाङ्गं सञ्जीवनमाशासे मञ्जुलमहिमानमञ्जनाभाग्यम् शम्बरवैरिशरातिगमम्बुजदलविपुललोचनोदारं कम्बुगलमनिलदिष्टं बिम्बज्वलितोष्टमेकमवलम्बे दूरीकृतसीतार्तिः प्रकटीकृतरामवैभवस्फूर्तिः दारितदशमुखकीर्तिः पुरतो मम भातु हनुमतो मूर्तिः वानरनिकराध्यक्षं दानवकुलकुमुदरविकरसदृशं दीनजनावनदीक्षं पवनतपः पाकपुञ्जमद्राक्षम् एतत्पवनसुतस्य स्तोत्रं यः पठति पञ्चरत्नाख्यं चिरमिह निखिलान् भोगान् भुङ्क्त्या श्रीरामभक्तिभाग् भवति इति श्रीमच्छङ्कराचार्यकृतो हनुमत्पञ्चरत्नम्। श्री हनुमा जय जय हनुमान।